श्रीगुरुभ्यो नमः। श्री आदित्यस्तवं। ब्रह्मोवाच नमस्ये यन्मयं सर्वमेतत्सर्वमयश्च यः विश्वमूर्तिः परञ्ज्योतिर्यत्तध्यायन्ति योगिनः यरुङ्मयो यो यजुषां निधानं साम्नां च यो निरचिन्त्यशक्तिः त्रयीमयः स्थूलतयार्धमात्र परस्वरूपो गुणपारयोग्यः त्वां सर्वहेतुं परमं च वेद्य माद्यं परं ज्योतिरवेद्यरूपं स्थूलं च देवात्मतया नमस्ये भास्वन्तमाद्यं परमं परेभ्यः सृष्टिं करोमि यदहं तव शक्तिराद्या तत्प्रेरितो जलमहीपवनाग्निरूपां तद्देवतादिविषयां प्रणवाद्यशेषां नात्मेच्छया स्थितिलयावपि तद्वदेव वह्निस्त्वमेव जलशोषणतः पृथिव्याः सृष्टिं करोषि जगतां च तथाद्यपाकं व्यापी त्वमेव भगवन् गगनस्वरूपं त्वं पञ्चधा जगदिदं परिपासि विश्वं यज्ञैर्यजन्ति परमात्मविदो भवन्तं विष्णुस्वरूपमखिलेष्टिमयं विवस्वन् ध्यायन्ति चापि यतयो नियतात्मचित्ताः सर्वेश्वरं परममात्मविमुक्तिकामा नमस्ते देवरूपाय यज्ञरूपाय ते नमः परब्रह्मस्वरूपाय चिन्त्यमानाय योगिभिः उपसंहार तेजो यत्तेजसः संहतिस्तव सृष्टेर्विधाताय विभो सृष्टौ चाहं समुद्यतः मार्कण्डेय उवाच इत्येवं संस्तुतो भास्वान् ब्रह्मणा सर्गकर्तृणा उपसंहृतवांस्तेजः परं स्वल्पमदारयत् चकार च ततः सृष्टिं जगतः पद्मसम्भवः तथा तेषु महाभागः पूर्वकल्पान्तरेषु वै देवासुरादीन् मर्त्यांश्च पश्वादीन् वृक्षवीरुदः ससर्ज पूर्ववद्ब्रह्मा नरकांश्च महामुने इति श्रीमार्कण्डेयपुराणे शततमोऽध्याये ब्रह्मकृत श्री आदित्यस्तवं सम्पूर्णं शुभम्।